प्रतिज्ञा अनुशीलनम्। भारतवर्षः अस्माकं देशः भारतीय वयं सर्वे भ्रातरः भगिन्यः च अस्माकं देशः प्राणादपि प्रियः अस्ति एतस्य समृद्धो विविध संस्कृतिषु च वयं सर्वे गौरवम् अनुभवामः वयम् एतस्य सहयोग्य अधिकारिणां भवितुं प्रतिज्ञा कुर्मः वयं स्व मातृपितॄणाम् आचार्यगुरूणां च सम्मानं करिष्यामः तथा सर्वे सह शिष्टताया व्यवहारं करिष्यामः वयम् अस्माकं देशं तथा देशवासिनां च प्रति समर्पितचित्ता भवितुं प्रतिज्ञा कुर्मः तेषां कल्याणे समृद्धो चैव अस्माकं शुभं निहितम् अस्ति जयतु भारत।